ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविन्दनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजुःसाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यतः पठेत् शनैश्चरकृता पीडा न कदाचिद्भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा
गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्र पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्ये स्यात् गृहाद्गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋगुजसाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दश नामानि प्रातरुत्थाय पठेद शनेश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्र गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्र पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः
शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्ये स्यात् गृहाद्गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋगुजसाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दश नामानि प्रातरुत्थाय पठेत् शनेश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय।
ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात्। गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजुजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शं शनैश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरी शनैश्चरो मन्द पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यतः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात्। गृहात् गतो येन पुनः प्रजाति
तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शं शनैश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहाद्गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते।
ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः। सौरीशनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दशनामानि प्रातरुत्थायतः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात्। गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजुःसाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः। सौरीशनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दशनामानि प्रातरुत्थायतः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः
शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविन्दनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यतः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे
विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्र पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋगुजसाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यतः पठेत् शनैश्चरकृता पीडा न कदाचिद्भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्र गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्र पशवो मृगेन्द्र वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र
सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजुजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यतः पठेत् शनैश्चरकृता पीडा न कदाचिद्भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः।
प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्ये स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋगुजसाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यतः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्ये स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता
हरीशो हरते च पिनाकी एकस्त्रिधा ऋगजुजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शं शनैश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरी शनैश्चरो मन्द पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यतः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋगजुजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शं शनैश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शं शनैश्चराय नमः। कोणस्थपिङ्गलो
बभ्रुकृष्णो रौद्रान्तको यमः सौरी शनेश्चरो मन्द पिप्पलादिनः संस्तुतः एतानि दश नामानि प्रातरुत्थाय पठेद शनेश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शं शनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरी शनेश्चरो मन्द पिप्पलादिनः संस्तुतः एतानि दश नामानि प्रातरुत्थाय पठेद शनेश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शं शनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः
कृष्णशनी पिङ्गलमन्दसौरेः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरी शनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दशनामानि प्रातरुत्थाय पठेत् शनेश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरेः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ
ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात् गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋग्यजस्साममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरी शनेश्चरो मन्द पिप्पलादिनः संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यतः पठेत् शनेश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोकोनन्तो रुद्रजमोऽथ बभ्रुः कृष्णशनी पिङ्गलमन्दसौरीः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। सुरासुरा किं पुरुषगेन्द्रा गन्धर्वविद्याधरपन्नगांश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन
तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। तिलैर्यवेमाशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि तस्मै सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। अन्यप्रदेश्वा स्वगृहं प्रविष्ट स्तदीयवारे स नरः सुख्यः स्यात्। गृहात् गतो येन पुनः प्रजाति तस्मै नमः श्रीरविनन्दनाय। ॐ स्रष्टा स्वयंभूर्भुवनस्तत्राता हरीशो हरते च पिनाकी एकस्त्रिधा ऋगुजसाममूर्तिर्तस्मै नमः श्रीरविनन्दनाय। ॐ प्रां प्रीं प्रौं शंशनेश्चराय नमः। शन्याष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत् सौख्यं भुव्योक्तयेतु प्राप्नोति निर्वाणपदं ददन्ते। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः। कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सौरीशनेश्चरो मन्द पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यतः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। ॐ प्रां प्रीं प्रौं सः शंशनेश्चराय नमः।